यजमानस्य गोत्रस्य कौण्डन्यगोत्रस्य रामकृष्णानामधेयस्य मधुबिन्दुनम्याः अगस्त्यकृष्णानामधेयस्य अनुराधानक्षत्रे सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामिदिव्यानुग्रहाणां व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य गुण्डमणि महर्षि गोत्रस्य कुमरन्नामधेयस्य मिथुनरासो तिरुवादिरा नक्षत्रे अनितानम्याः पुनर्वसु नक्षत्रे मिथुनरासो जातस्य तनुजनामधेयस्य पूरटादि नक्षत्रे कुम्भरासो जातस्य सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य ओके नेम प्रसादनामधेयस्य पूर्वनक्षत्रे दिव्यानम्याः त्रिकेटा नक्षत्रे आदिरानम्याः विशाखा नक्षत्रे सहकुटुम्बानां क्षेमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं दिव्यानुग्रहाणां श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां सत्यं पौर्णमिकाले व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य आत्रेयस्य गोत्रस्य भरणी नक्षत्रे श्रीकांत नामधेयस्य पुनर्वसु नक्षत्रे नागसवितानम्याः पूर्वाभद्रा नक्षत्रे श्रियानम्याः विशाखा नक्षत्रे सात्विक नामधेयस्य सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां पौर्णमिकाले व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य संकृतिगोत्रस्य श्रीधर नामधेयस्य कृत्तिका नक्षत्रे ऋषभदासो जातस्य सवितानम्याः पुष्या नक्षत्रे श्रीराम नामधेयस्य आरुद्रा नक्षत्रे विक्रम नामधेयस्य अनुराधा नक्षत्रे सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां पौर्णमिकाले व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य धान्यालगोत्रस्य पूर्वाषाढ नक्षत्रे नागेश्वरराव नामधेयस्य पूर्वाभद्रा नक्षत्रे रानी रत्नकुमारी नम्याः हस्ता नक्षत्रे पूजा नम्याः हस्ता नक्षत्रे हर्ष नामधेयस्य सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां पौर्णमिकाले व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य पद्मनाभगोत्रस्य वीरानामधेयस्य रोहिणी नक्षत्रे मालिनी नम्याः मघा नक्षत्रे अमर नामधेयस्य पुष्या नक्षत्रे रोहित नामधेयस्य चित्रा नक्षत्रे खाय नाम्याः भरणी नक्षत्रे मित्रा नाम्याः हना नाम्याः सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां पौर्णमिकाले व्रतपूजां करिष्ये। यजमानस्य गोत्रस्य गुरुमुडियात् गोत्रस्य केतनाद्रं नामधेयस्य कल्याणीपुराण नक्षत्रे विक्रम उत्तरा नक्षत्रे विजय विशाखा नक्षत्रे मनिता विशाखा नक्षत्रे रुक्मिणी नम्याः स्वाति नक्षत्रे सहकुटुम्बानां क्षमस्तर्यायुलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थम् इष्टकाम्यात् तपलसिद्ध्यर्थं श्री सत्यनारायण स्वामी दिव्यानुग्रहाणां व्रतपूजां करिष्ये।
जमानस्य गोत्रस्य शिवगोत्रस्य उत्तरटादिनक्षत्रे उत्तपन्नामधेयस्य रोहिणीनक्षत्रे शान्तानाम्याः चित्रानक्षत्रे पळनियप्पन्नामधेयस्य यमिलीनाम्याः हस्तानक्षत्रे तुलसीनाम्याः सदपिशानक्षत्रे मीनाक्षीनाम्याः अविटानक्षत्रे गायत्रीनाम्याः उत्तरटादिनक्षत्रे भैरवन्गणेशनामधेयस्य अनुराधानक्षत्रे ब्रह्मनामधेयस्य मूलानक्षत्रे मल्लियम्मैनाम्याः कृत्तिकानक्षत्रे किरण्नामधेयस्य सदभिषानक्षत्रे वीरलक्ष्मीनाम्याः वालीनाम्याः सह कौण्डिन्यगोत्रस्य केटानक्षत्रे रघुपतिनामधेयस्य उत्तरानक्षत्रे जानकीनाम्याः पुनर्वसुनक्षत्रे कार्तिकनामधेयस्य पूर्वाषाढानक्षत्रे हरिणीनाम्याः मृगशिरीषानक्षत्रे निकोलनामधेयस्य सहानानाम्याः विशाखानक्षत्रे सहकुटुम्बानां क्षमस्तर्याजुलारोग्य ऐश्वर्याणामभिध सत्यनारायणस्वामिव्रतपूजां करिष्ये यजमानस्य गोत्रस्य कौण्डिन्यगोत्रस्य रोहिणीनक्षत्रे मीनाक्षीनाम्याः सदभिषानक्षत्रे सुकुमारनामधेयस्य विशाखानक्षत्रे गायत्रीनाम्याः पुष्यानक्षत्रे ऋषिकेशनामधेयस्य स्वातिनक्षत्रे तारिणीनाम्याः सहकुटुम्बानां क्षमस्तर्याजुलारोग्य ऐश्वर्याणामभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायणस्वामी दिव्यानुग्रहाणां श्रीव्रतपूजां करिष्ये मुनिभद्रऋषिगोत्रस्य माणिक्यालनामधेयस्य श्रीनिवासनामधेयस्य सूर्यकान्तनामधेयस्य सूर्यकलानाम्याः प्रणीतनामधेयस्य यज्ञवल्क्यऋषिगोत्रस्य राघवाचार्यनामधेयस्य प्रणवीनाम्याः कात्यायनीनाम्याः अभयेन्द्रां नामधेयस्य सहकुटुम्बानां क्षमस्तरी सत्यनारायणस्वामी व्रतपूजां करिष्ये यजमानस्य गोत्रस्य अमर्जित् नामधेयस्य मूलानक्षत्रे अमर्जित् नामधेयस्य मूलानक्षत्रे यामिनीनाम्याः पुनर्वसुनक्षत्रे अभिजित् कृत्तिकानाम्याः पूजा कृत्तिकानाम्याः आनिका स्वातिनक्षत्रे नियम नाम्याः उत्तराषाढानक्षत्रे निखिल पुष्यानक्षत्रे नश्नानाम्याः पूर्वाभद्रानक्षत्रे मैरानाम्याः उत्तराषाढानक्षत्रे शिबानीनाम्याः स्वातिनक्षत्रे सहकुटुम्बानां क्षमस्तर्य आयुरारोग्यैश्वर्याणामभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायणस्वामी व्रतपूजां करिष्ये यजमानस्य गोत्रस्य निकण्ठगोत्रस्य हरिकृष्णानामधेयस्य शमीनक्षत्रे आदितीनाम्याः पुनर्वसुनक्षत्रे सिद्धार्थनामधेयस्य पूर्वफल्गुनीनक्षत्रे सहकुटुम्बानां क्षमस्तर्य आयुरारोग्यैश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं श्री सत्यनारायणस्वामी व्रतपूजां करिष्ये भारद्वाजगोत्रस्य आरिद्रानक्षत्रे केशवनामधेयस्य माणिक्यानाम्याः धनिष्ठानक्षत्रे रोहन्नामधेयस्य अनुराधानक्षत्रे विष्णुगोत्रस्य केतन्नामधेयस्य आरुद्रानक्षत्रे सन्ध्यानाम्याः विशाखानक्षत्रे लीलानाम्याः आरुद्रानक्षत्रे वेदानाम्याः आरुद्रानक्षत्रे शेलनामधेयस्य धनिष्ठानक्षत्रे सहकुटुम्बानां क्षमस्तर्यायुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थं सत्यनारायणस्वामी व्रतपूजां करिष्ये यजमानस्य गोत्रस्य ऐनकुलगोत्रस्य मधुसूदनामधेयस्य कस्तूरीनाम्याः शिवकुमारनामधेयस्य कृष्णप्रियङ्कानाम्याः चन्दन्नामधेयस्य वीणामाधवीनाम्याः सहकुटुम्बानां क्षमस्तर्यायुरारोग्य श्री सत्यनारायणस्वामी व्रतपूजां करिष्ये यजमानस्य गोत्रस्य शिवगोत्रस्य सूर्यमूर्तिनामधेयस्य बद्नीनक्षत्रे राजानामधेयस्य बद्नीनक्षत्रे राजा पुनर्वसुनक्षत्रे विजयश्रीनाम्याः मृगशिरीषानक्षत्रे आनन्दनामधेयस्य अनुषानक्षत्रे सन्तोषविशाखानक्षत्रे सुन्दररामन्नामधेयस्य पुरानक्षत्रे राजलक्ष्मीनाम्याः स्वातिनक्षत्रे सरवणन्नामधेयस्य मृगशिरीषानक्षत्रे सहकुटुम्बानां क्षमस्तर्य आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यार्थसिद्ध्यर्थं सत्यनारायणस्वामी व्रतपूजां करिष्ये నెక్ అది లేదా
అది అవునా? చైన్ కన్నా క్లిప్ చైన్ కన్నా దీనికి Everybody repeat. Om Shuklam Bharadram Vishnum Sashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarvabhighna Upashantaye Yasyat Vyadada Vaktradhyaha Padishadya Parashatam Vighram Nignanti Satatam Vishvaksenam तमाश्रये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मी पतेते अङ्घ्रियुकं स्मरामि अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्या अभ्यन्तरः शुचिः मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीराम स्मरणेनैव व्यपोहति न संशयः श्रीराम राम राम तिथिर्विष्णुः तथा वारः नक्षत्रं विष्णुरेव च योगश्च करणं चैव सर्वं विष्णुमयं जगत् हरि ओं तत् श्रीगोविन्द गोविन्द गोविन्द अस्य श्री भगवतः महापुरुषस्य विष्णुः आज्ञया प्रबद्ध मानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे पुष्करद्वीपे अमेरिकादेशे गोतीर्थखण्डे मेरोः पश्चिमे पार्श्वे सहाप्ते अस्मिन् वर्तमाने व्यवहारिके प्रभवाति षष्ठी संवत्सराणां मध्ये शोभकृत् नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुणमासे शुक्लपक्षे पौर्णम्यां शुभतिथौ वासरः भानुवासर युक्तायाम् उत्तरफल्गुनी नक्षत्र युक्तायां शुभनक्षत्र शुभयोग शुभकरुण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमि नीला नायिका समेत प्रसन्न वेंकटेश्वर स्वामी सन्निधौ रमादेवी सहित सत्यनारायण स्वामी कटाक्ष सिद्ध्यर्थं मम सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्यविजय अभय आयुः
आरोग्य ऐश्वर्याणाम् अभिवृद्ध्या सिद्ध्यर्थम् इष्टकाम्य अनुकूल सिद्ध्यर्थं सकल कार्य अनुकूल सिद्ध्यर्थं सर्वाभीष्ट सिद्ध्यर्थं समस्त मंगल कार्याणाम् आनुकूल्यता सिद्ध्यर्थं मम पुत्राणां पुत्र्याणां सद्विद्या पारंगता अनुग्रह सिद्ध्यर्थं सद्विवाह कार्य अनुग्रह सिद्ध्यर्थं उद्योग व्यापार अष्टैश्वर्य सिद्ध्यर्थं आचंद्रार्क वंश अभिवृद्ध्या सिद्ध्यर्थं पुत्र पौत्रादि अभिवृद्ध्या सिद्ध्यर्थं आदित्यादि नवग्रह दोष निवारण सिद्ध्यर्थं जन्मलग्न वशात् नामनक्षत्रे नामराशि वशात् श्री सत्यनारायण स्वामी परिपूर्णता कटाक्ष सिद्ध्यर्थं पौर्णमी दिनांक काले सत्यनारायण व्रत पूजाम् आचार्य मुखेन कारयिष्ये तदंगं निर्विघ्नेन परिसमा अवाप्त्यर्थं महागणपति पूजां करिष्ये अष्टदिक्पालक पूजां करिष्ये पंचलोक पालक पूजां करिष्ये आदित्यादि नवग्रह पूजां करिष्ये डूइंग प्रार्थना एवरीबॉडी ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपवस्त्रवस्त्रमं ज्येष्ठराजन् ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ओम श्री महागणपतये नमः। ओम श्री महागणपतये नमः। ध्यायामि आवाहयामि आसनं समर्पयामि। अगजानन पद्मार्गं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। महागणपतये नमो नमः। ओम श्री महागणपतये नमः। ध्यायामि आवाहयामि आसनं समर्पयामि। वो मध्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। स्नापयामि स्नानान्तरमाचमनीयं समर्पयामि। वस्त्रोपवीदात् यज्ञोपवीदा आपदनात् अक्षतान् समर्पयामि। पुष्पमालिकां समर्पयामि। पुष्पैः पूजयामि। ओम श्री महागणपतये नमः। ओम सुमुखाय नमः। ओम एकदन्ताय नमः। ओम कपिलाय नमः। ओम गजकर्णिकाय नमः। ओम लंबोदराय नमः। ओम निकटाय नमः। ओम विघ्नराजाय नमः। ओम धूमकेतवे नमः। ओम बालचन्द्राय नमः। ओम शूर्पकर्णाय नमः। ओम हेरम्भाय नमः। ओम स्कन्दपूर्वजाय नमः। ओम विकटाय नमः। ओम विघ्नराजाय नमः। ओम श्री महागणपतये नमो नमः। नानाविधपरिमल पत्रपुष्पाणि पूजां समर्पयामि। ओम श्री महागणपतये नमः। ओम भूर्भुवस्सुवः देवस्य त्वादिविदप्रसवे अश्विनो बाहुभ्याम् पूष्णो हस्ताभ्याम्। ओम श्री महागणपतये नमः। काश्मीरफलं निवेदयामि। देवस्य त्वादिविदप्रसवे अश्विनो बाहुभ्याम् पूष्णो हस्ताभ्यां नैवेद्यानन्दा आचमनीयं समर्पयामि। ओम श्री महागणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम श्री महागणपतये नमो नमः। जय बोलो गणेश भगवान की।
ओम श्री महागणपतिपूजां समर्पयामि। तदङ्गं श्रीकलशपूजां करिष्ये। अस्मिन् कुम्भे श्रीवरुणं पुण्डरीकाक्षं ध्यायामि। वरुणमावाहयामि। ओं दत्त्वायामि ब्रह्मणा वन्दमानशदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह पौर्दिशकं समानाजिप्रमोषीः। ओम अपां पतये नमः। ओम अग्रवाहनाय नमः। ओम जलाधिपतये नमः। ओम पाशहस्ताय नमः। ओम जुम्भगाय नमः। ओम पश्चिमाधिपतये नमः। श्रीवरुणमूर्तये नमः। नानाविधपरिमल पत्रपुष्पाणीं पूजां समर्पयामि। ओम श्रीवरुणाय नमः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ओम श्रीवरुणाय नमः। ओम अर्घ्यं समर्पयामि। अदयोः पाद्यं समर्पयामि। हे आचमनीं समर्पयामि। स्नापयामि। स्नानाद्रवाचमनीं समर्पयामि। स्त्रोपवीदाद्यज्ञोपवीद आमदनार्थे अक्षतान् समर्पयामि। ओम श्रीवरुणाय नमः। ओम श्री पंचलोकपालकपूजां करिष्ये। ओम श्री पंचलोकपालकपूजां करिष्ये। ओम एकदन्धाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। श्रीमहागणपतिं लोकपालकं ध्यायामि। आवाहयामि। आसनं समर्पयामि। ओम वेदात्मकाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। ब्रह्मन् लोकपालकं ध्यायामि। आवाहयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। विष्णुं लोकपालकं ध्यायामि। आवाहयामि। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। रुद्रं लोकपालकं ध्यायामि। ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। दुर्गीं लोकपालकीं ध्यायामि। आवाहयामि। आसनं समर्पयामि। शङ्खं श्रीशार्ङ्गं सदां श्रीसवाहनं सुशक्तिपरिवारं पत्नीपुत्रपरिवारसमेतं श्रीपञ्चलोकपालकदेवताभ्यो नमः। सर्वोपचारपूजान् अक्षतान् समर्पयामि। ओम आदित्यादि नवग्रहपूजां करिष्ये। ओम आसत्येन रजसा वर्तमानो निवेशयन्नमृतदम्पत्यं च हिरण्यजेन सवितारसेना देवोजादिभुवना विपश्यन् अग्निं दूतं प्रणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य शुक्रतुं येषामीशे पशुपतिः पशूनां चतुष्पदामुदजद्विपदां निष्क्रीतो यज्ञयं भागमेतु राजस्पोषा यजमानस्य सन्तु। एवरीबडी रिपीट। अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं सूर्यग्रहं ध्यायामि। आवाहयामि। सूर्यग्रहाय नमः। आप्याजस्सु समेतु ते विश्वतः सोमवृष्णयं भवावाजस्य सङ्गते अप्सु मे सोमो ब्रवीदन्तद्विश्वानि भेषजा अग्निं च विश्वशम्भोमापश्च विश्वभेषजीः। गौरीमिमासलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवषे सहस्राक्षरात् परमे व्योमन्। अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं चन्द्रग्रहं ध्यायामि। आवाहयामि। चन्द्रग्रहाय नमः। ओम अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अयम् अपाकुं प्रेताकुं सुजिन्मति स्योना पृथिवी भवानक्षद्रानिवेशनी यश्चान शर्मसप्रथाः क्षेत्रस्य पतिना वयगं हितेनेव जयामसि गामश्वं बोधयित्वा सुनो मृडादीदृशे। अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं अंगारग्रहं ध्यायामि। आवाहयामि। ओम उद्बुध्यस्वाग्ने प्रतिजागृह्य नमष्टापूर्तेतकं सृजेथामयं च पुनः कृन्मग्स्वापितरञ्जुबाणमन्वादाकुं सीत्वयुतन्तुमेदम् इदं विष्णुरपि चक्रमे त्रेधानतदेवतं समूढमस्य पाकुं शुदे। अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं बुधग्रहं ध्यायामि। आवाहयामि। ओम बृहस्पतेर्यदर्योदहाद्विमद्विभादिकृतमज्जनेषु यद्दीरयच्छवसुतप्रजात तस्माशुद्रविनन्देहि चित्रम् इन्द्रमदत्महि पाहि सोम यथा शार्यातेऽपि वत्सुतस्य तव प्रणीति तपशोरुषन्मन्नाभिवासन्ति कवयस्सु यज्ञाः
ब्रह्मजज्ञानं प्रथममुदस्ताद्विषेमतस्सदजोबेन आवाह सबुद्धिया बमा सविष्टा सदस्य योनिमसदस्य विवाह अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं बृहस्पतिग्रहं ध्यायामि आवाहयामि ओं प्रभशुक्राय भानवे वरद्वं हव्यं मदिञ्चाग्निजे सुपूतं यो देव्यानि मानुषा जनोगुंषि अन्तर्विश्वानि विद्मनाजिगाति इन्द्राणी माशुना सुपत्नीमहमश्रमं न ह्यस्यापदञ्जन जतसामृतेपतिः इन्द्रं वो विश्वदस्पति हवामहे जनेभ्यः अस्माकमस्तु केवलः अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं शुक्रग्रहं ध्यायामि आवाहयामि शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिश्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि पतिता बभूव यत्कामास्ते जगमस्तन्नोऽस्तु पजिग्स्यामपतयोदयीनाम् यमय्यमप्रस्तरमाहि श्रीराङ्गिरोभिः पितृभिः संविधानः आत्मा मन्त्रा कविशस्त्वावहन्तेनाराजन हविषामादयस्व अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं शनीश्वरग्रहं ध्यायामि आवाहयामि ॐ कयानश्चित्रा भवदोदे सदा वृधः सखा कयासचेष्टया वृदा आयङ्गोः प्रश्निरक्रमेत सदं मातरं पुनः पितरं च प्रियं सुवः यत्ते देवेन तदावबन्धादमग्रीवा सुविजत्यम् इदं ते तद्विश्याम्यायुषो न मध्या ददा जीवः पितमुग्धिप्रमुक्ताः अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं राहुग्रहं ध्यायामि आवाहयामि केतुं ग्रन्मन्नकेतवेपेशो मर्यापेशसे समुसद्भिदजायताः ब्रह्मादेवानां पदवीः कवीनां ऋषद्विप्राणां महिषो मृगाणां शेनो गध्रानागस्वतिधन्वनानाकं सोमः पवित्रमत्येदिदे भन्ने सचित्रचित्रं जदयन्नमस्मे चित्रक्षत्रं चित्रतमं वयोधां चन्द्रं रयं बुधवीरं बृहन्तं चन्द्रं चन्द्राभिघ्नदेयवस्व अतिदेवता प्रत्यतिदेवता सहिताय भगवन्तं केतुग्रहं ध्यायामि आवाहयामि आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमो नमः आदित्यादि नवग्रह देवताभ्यो नमो नमः अष्टदिक्पालक पूजां करिष्ये ॐ इन्द्राय नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं इन्द्रं दिग्बालकं ध्यायामि आवाहयामि ॐ इन्द्राय नमः अग्नये नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं अग्निं दिग्बालकं ध्यायामि आवाहयामि ॐ यमाय नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं यमं दिग्बालकं ध्यायामि आवाहयामि नैऋतये नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं नैऋतिं दिग्बालकं ध्यायामि आवाहयामि वरुणाय नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं वरुणं दिग्बालकं ध्यायामि आवाहयामि वायवे नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं वायुं दिग्बालकं ध्यायामि आवाहयामि कुबेराय नमः शार्ङ्गं सायुधं सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं कुबेरं दिग्बालकं ध्यायामि आवाहयामि ईशानाय नमः शार्ङ्गं सायुधं
सवाहनं सशक्ति पत्नीपुत्र परिवार समेतं ईशानं दिग्बालकं ध्यायामि आवाहयामि अष्टदिक्पालक देवताभ्यो नमो नमः। अद्य पूर्वोक्त एवं गुण विशेषेण विशिष्टायाम् अस्यां शुभदितौ अस्य देवदेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्रीभूमि रमादेवी सहित सत्यनारायण स्वामिनः कृपाकटाक्ष सिद्ध्यर्थं पौर्णमी काले व्रत सत्यनारायण व्रत पूजां ध्यान आवाहनं समर्पयामि। ध्यानं नीलवर्णं पीतवस्त्रं ध्यायेत् श्रीवत्स भूषितं गोविन्दं गोकुलानन्दं ब्रह्माद्यै रविपूजितं रमादेवी सहित सत्यनारायण स्वामिने नमो नमः। ध्यायामि आवाहयामि स्वामिन् सर्वजगन्नाथ यावत् पूजा वसानकं तावत्त्वं भक्तिभावेन बिम्बेऽस्मिन् कुम्भेऽस्मिन् चित्रपटेऽस्मिन् सन्निधिं कुरु। आगच्छ षोडश उपचार पूजां करिष्ये अभिषेक पूजां करिष्ये। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद भूमिं विश्वतो वृद्धा त्यतिष्ठन् दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनान्तिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पूरुषाः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि त्रिपादोद्भवतेत्पुरुषाः पादोऽस्येहा भवात् पुनः अतो विश्वं व्यक्रामते शासनानशने अभि अस्माद्भिराजजायत विराजो अधिपूरुषाः जातोऽत्यरिच्यत पश्चाद्भूमिमुथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्याशीदाद्यं ग्रीष्मजिह्वः शरद्दविः सप्तास्याषण्वदतयाः बृहत्तरमिधः कृताः देवा यद्यज्ञं तन्वाणाः अपध्नन् पुरुषं वशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृताः तेन देवायजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सन्बहुताः अमृतं बृहदाद्यं अशोकस्तागश्चक्रे वाजं जाने आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सन्बहुताः ऋचः सामानि जज्ञिरे छन्दागुं हि जज्ञिरे तस्मात् ऋजुस्तस्मात् जायत तस्मादश्वा जायन्त ये केचोभयादुदाः गावो हजज्ञिरे तस्माज्जाता अजावयाः यत्पुरुषं यदुदोः कदिधां व्यकल्पयन् मुखं किमस्य तो बाहु कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृताः ऊरोदतस्य यद्वैश्याः अभ्यागं शूद्रो अजायत द्रवा मनसो जाताः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षं शेष्णोऽध्योऽसमवर्तत अभ्यां भौमिद्यः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यबन्धन्तमसस्तु पादे संवानि रूपाणि विचित्य धीराः नामानि कृत्वाभिवदनीयदास्ते धाता पुरस्ताद्यमुदा जहाद शक्रप्रविद्वान् प्रतिशश्चदस्राः तमेवं विद्वान् अमृतः भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्
वेहनाकं महिमानस्य जगदे यत्र पूर्वे साध्या सन्ति देवाः अभ्यः शम्भोदः पृथं वेदसाक्षा विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते अस्य धीराः परिजानन् योनिं मरीचीनां पदमिच्छन्ति मेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् स्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनं व्यात्तम् इष्टं मणिहाना अमुं मणिहाना सर्वं मणिहाना ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षत्परमं प्रभुं विश्वरपरमं नित्यं विश्वं नारायणकं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्मतत्त्वन्नारायणः पराः नारायणपरो ज्योतिरात्मा नारायणः पराः च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थिताः अनन्तमव्ययं कविकुं समुद्रेन्दं विश्वशम्भवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निश्चाविदस्यान्तुनाभ्या उपदितिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महदे सन्ददकं शिराभिस्तुलं बध्यागोजुषन्निभं स्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं स्य मध्ये महानग्निर्विश्वाच्चिन्विश्वतोमुखः स्वोग्रभुग्व्यभजन् तिष्ठन् आहारमजरः कविः सन्दावैषि स्वं देहमापादतलमस्तकं स्य मध्ये मन्निशिखा नियोर्धा व्यवस्थिताः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वरा नीवादिशोक्तमत्तन्वि गीताभास्यादनोपमा स्याशिखाया मध्ये परमात्मा व्यवस्थिताः सब्रह्म शिवस्येन्द्रस्योक्षरः परमस्वराट् वदतकं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् उद्भरेदं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजासृजेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च कं वायुज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्म जायते नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सन्वानि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः
नारायणयेवेदकं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निर्विकल्पो निराख्यातः शुद्धदेव एको नारायणः नद्वितीयोऽस्ति कश्चित् य एवं भेदा स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपदिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनब्रवस्सन्वमायुरेति विन्दते प्रजापत्यं राजस्पोषं गोपत्यं ततो मृतत्वमश्नुत इति य एवं भेदा प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारमुकारमकार इति अनेकदा समभरत्तदेकतोमिति यमुत्वामुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रो भासगाः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदापन्मात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकारपरब्रह्मो एतदन्वेषितो योधीते प्रातरधीयानो रात्रिकृतं पापन्नाशयति छायमधीयानो दिविषकृतं पापन्नाशयति माध्यन्दिनमादित्याभिमुखो दीयानः पञ्चपादोपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषाणहं श्वपूर्वामृतमध्यामस्ति नादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषदां तां सोऽस्मितां हिरण्यप्राकारां माद्राञ्ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां स्वामिहोपह्वये श्रियं चन्द्रां प्रभातां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शतनमहं प्रपद्ये लक्ष्मीर्वेणिष्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वाः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या लक्ष्मीः उपैतवान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मितास्येऽस्मिन् कीर्तिमृद्धिं ददातु मे सुपिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च संवारिन्नुतमे ग्रहात् गन्धद्वारान् दुराधर्षा यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां त्वामिहोपह्वये श्रियं मनसः काममाभूतिं वाचः सत्यमधीमहि शूनागं रूपमन्नस्य मयि श्रीश्रयदायुषाः यद्धमेन प्रजा भूतामि सम्भवगद्दवा श्रियं वादय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि जिक्लीतवसमे गृहे स देवीं मातरग्रश्रियं वा संयमे कुले आद्रां यक्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधङ्गावोधा स्योश्वान् विन्देयं पुरुषाणहं
ॐ पद्मप्रिये पद्मिनि पद्महस्ते पद्मानये पद्मधराजताक्षी विश्वप्रिये विश्वमनोनकोले त्वत्पादपद्मं मयि सन्निधस्व ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् शन्नो मित्रशं वरुणः शन्नो भवत्तर्यमा अन्नजिन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्तिः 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 शन्नो मित्रशं वरुणः शन्नो भवत्पर्यमा अन्नजिन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीद तद्भक्तारमावीद आवीन्माम् आवीद्भक्तारम् ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 तच्छयोरावनीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगाद्भेषजं शन्नो अस्मद्भिपदे तञ्चतुष्पदे ॐ शान्तिः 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 युवासुभासाः परिवीदागाः समुश्रेयान् भवति जायमानः गन्धीरासक्तवयमुन्नयन्ति स्वाधियो मनसा ते भजन्ताः श्री सत्यनारायण स्वामिने नमः नूतनवस्त्रसमर्पणं समर्पयामि ॐ श्री सर्वाङ्गानि पूजयामि ॐ नारायणाय नमः पादौ पूजयामि ॐ कालस्वरूपिणे नमः जङ्घे पूजयामि ॐ जगन्नाथाय नमः जानुनी पूजयामि ॐ जगद्गुक्षये नमः गुक्षिं पूजयामि ॐ कमलनाभाय नमः नाभिं पूजयामि लक्ष्मीविलसते वक्षसे नमः वक्षस्थलं पूजयामि ॐ चक्रादिहस्ताय नमः हस्तान् पूजयामि ॐ चतुर्बाहवे नमः बाहून् पूजयामि ॐ श्रीकण्ठाय नमः कण्ठं पूजयामि ॐ चन्द्रमुखाय नमः मुखं पूजयामि ॐ सत्यवाचे नमः वक्त्रं पूजयामि ॐ रवीन्द्रलोचनाय नमः नेत्रे पूजयामि ॐ दिक्श्रोत्रधराय नमः श्रोत्रे पूजयामि ॐ सर्वव्यापिने नमः शिरसः पूजयामि श्री सत्यनारायणस्वामिने नमः सर्वाङ्गानि पूजयामि श्री वेदोक्तमन्त्रपुष्पाणिं स्वर्णपुष्पाणिं समर्पयामि पुष्पं परे कृपेट ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वेदोक्तमन्त्रपुष्पाणि स्वर्णपुष्पाणिं समर्पयामि एव्रिबडि रिपीट अद्य पूर्वोक्त एवं गुण विशेषेण शिष्टायाम् अस्यां शुभदितौ सत्यनारायण स्वामी व्रत पूजा काले अष्टोत्तर शत नामार्चनं समर्पयामि ओम सत्यदेवाय नमः ओम सत्यात्मने नमः ओम सत्यभूताय नमः ओम सत्यपुरुषाय नमः ओम सत्यनाथाय नमः ओम सत्यसाक्षिणे नमः ओम सत्ययोगाय नमः ओम सत्यज्ञानाय नमः ओम सत्यज्ञानप्रियाय नमः
ओम सत्यनिधये नमः ओम सत्यसंभवाय नमः ओम सत्यप्रभवाय नमः ओम सत्येश्वराय नमः ओम सत्यकामिने नमः ओम सत्यपवित्राय नमः ओम सत्यसंकल्पाय नमः ओम सत्यप्रजापतये नमः ओम सत्यविक्रमाय नमः ओम सत्यसिद्धाय नमः ओम सत्य अच्युताय नमः ओम सत्यवीराय नमः ओम सत्यभोगाय नमः ओम सत्यधर्माय नमः ओम सत्यसन्तुष्टाय नमः ओम सत्यवराहाय नमः ओम सत्यपारणाय नमः ओम सत्यपूर्णाय नमः ओम सत्य औषधाय नमः ओम सत्यशाश्वताय नमः ओम सत्यप्रवर्धनाय नमः ओम सत्यविभवे नमः ओम सत्यज्येष्ठाय नमः ओम सत्यविक्रमाय नमः ओम सत्यधन्विने नमः ओम सत्यमेधाय नमः ओम सत्यधीराय नमः ओम सत्यक्रतवे नमः ओम सत्यकालाय नमः ओम सत्यवत्सलाय नमः ओम सत्यवसवे नमः ओम सत्यमोघाय नमः ओम सत्यरुद्राय नमः ओम सत्यब्रह्मणे नमः ओम सत्यमृताय नमः ओम सत्यवेदांगाय नमः ओम सत्यचतुर्थात्मने नमः ओम सत्यभोक्त्रे नमः ओम सत्यशुचये नमः ओम सत्यार्चिताय नमः ओम सत्येन्द्रियाय नमः ओम सत्यस्वर्गाय नमः ओम सत्यनियमाय नमः ओम सत्यवेदाय नमः ओम सत्यवेद्याय नमः ओम सत्यपूषाय नमः ओम सत्यमायाय नमः ओम सत्यमोहाय नमः ओम सत्यसुन्दराय नमः ओम सत्यसागराय नमः ओम सत्यतपसे नमः ओम सत्यसिंहाय नमः ओम सत्यमृगाय नमः ओम सत्यलोकपालकाय नमः ओम सत्यस्थिराय नमः ओम सत्य औषधाय नमः ओम सत्यदिग्बालकाय नमः ओम सत्यधनुर्धराय नमः ओम सत्यभुजाय नमः ओम सत्यवाक्याय नमः ओम सत्यगुरवे नमः ओम सत्यज्ञायाय नमः ओम सत्यसाक्षिणे नमः ओम सत्यसम्प्रदाय नमः ओम सत्यसम्प्रदाय नमः ओम सत्यवह्नये नमः ओम सत्यवायवे नमः ओम सत्यशिक्षकाय नमः ओम सत्य आनन्दाय नमः ओम सत्यनीरजाय नमः ओम सत्यश्रीपादाय नमः ओम सत्यगुह्याय नमः ओम सत्ययोधराय नमः ओम सत्यहृदयाय नमः ओम सत्यकमलाय नमः ओम सत्यनालाय नमः ओम सत्यहस्ताय नमः ओम सत्यबाहवे नमः ओम सत्यजिह्वाय नमः ओम सत्यमुख्याय नमः ओम सत्यदंष्ट्राय नमः ओम सत्यनाशिकाय नमः ओम सत्यश्रोत्रे नमः ओम सत्यचक्षुषे नमः ओम सत्यशिरसे नमः ओम सत्यमकुटाय नमः ओम सत्याम्भराय नमः ओम सत्य आभरणाय नमः ओम सत्य आयुधाय नमः ओम सत्यश्रीवल्लभाय नमः ओम सत्यगुप्ताय नमः ओम सत्यधृताय नमः ओम सत्यभामारथाय नमः ओम सत्यग्रह रूपिणे नमः ओम श्री सत्यनारायण स्वामिने देवताभ्यो नमो नमः नानाविध परिमल पत्रपुष्पाणि पूजां समर्पयामि ओम भूर्भुवस्सुवः देवस्य त्वादिविदप्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्यां नानाविधानि फलानि निवेदयामि नारायणस्वामिने नमः ओम भूर्भुवस्सुवः देवस्य त्वादिविदप्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां भूर्भुवस्सुवः देवस्य त्वादि प्रभो गणपतये नमः पंचलोकपालक अष्टदिक्पालक देवता नवग्रह देवताभ्यो नमः गणाय नमः अवाहिताभ्यो देवताभ्यो नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सत्यनारायणस्वामिने नमः Everybody please stand up slowly.
Yeah, repeat. Om Yani Kani Cha. Yeah, turn around 3 times clockwise. Papani Janmantara Kritani Cha Tani Tani Vinashyanti Pradakshinam Pade Pade Yanmaya Bhakti Yuktena Patra Pushpam Phalam Jalam Niveditancha Naivedyam Tadgrihana Anukampaya Mantrahinam Kriyahinam Bhaktihinam Janadhana Yatpujidam Mayadeva Paripurnam Tadastute Amogham Pundarikaksham Narasimham Daityasudanam Rishikesham Jagannatham Vagisham Varadayakam Gunatrayam Gunadhitam Govindam Garudadbhajam Janadhanam Janadhitam Janaki Harivallabham Satyanarayanam Devam Vandeham Kamata Prabhum Leelaya Vitatam Vishwam Yena Tasmai Namo Namaha Satyanarayana Swamine Namo Namaha Jai Bolo Satyanarayana Bhagavan Ki Satyanarayana Swami Brata Puja Kale Katha Shravana Parayanam Karishye. Everybody doing Namaskaram one time, Sastang Namaskaram. Sri Satyanarayana Swami Katha, Chapter 1, Shaunaka and 88,000 other rishis assembled at the forest of Naimisharanya and asked Maharishi Suta, the narrator of Purana, O Maharshi, please tell us how mankind can attain salvation. Maharshi Suta answered, even Narada Muni had asked Lord Vishnu, the consort of Lakshmi, the same question. Let me repeat what Lord Vishnu told Narada. Please listen carefully. Narada, during one of his regular journeys to various worlds, came to the earth. There he saw people suffering as a result of their past deeds. To remove their suffering and offer salvation, Narada traveled to Vishnu Loka and found Lord Vishnu adorned with conch, chakra, gada, and lotus in his 4 hands and a garland around his neck. Narada spoke humbly, O Supreme Lord, the Savior of destitute and the troubled, I surrender at thy feet. Lord Vishnu greeted Narada and asked, tell me what you want, and I will fulfill your wishes. Narada replied, O Bhagavan, people on earth are suffering in many ways as a result of their past sinful deeds. Please bestow thy grace and reveal to me as to how they can be helped. Lord Vishnu replied, mankind can get rid itself of all sorrows by performing a puja called Satyanarayana Puja. This puja, when performed according to religious rites, will bring happiness, peace of mind, and wealth in this life and salvation beyond. On hearing this, Narada was filled with joy and addressed Lord Vishnu, O Lord, in your infinite grace, please tell me the details of puja that you have just mentioned, how and when to perform it, and who has performed it before. Lord Vishnu answered, this puja can be performed on a full moon day. One must invite his friends and relatives and perform the puja with devotion, offering fruits, ghee, milk, curd, butter, wheat flour, sugar and honey to God. After the puja is completed, he must read the story of Lord Satyanarayana and then distribute prasadam to everyone. The puja thus performed will bring fulfillment
of one's wishes. Particularly in Kali Yuga, this puja can bring contentment. Maharshi Suta continued addressing the assembled rishis. O rishis, I will now tell you who have all observed the Satyanarayana Vrata in the past. Once there lived a very poor Brahmin in the beautiful city of Kashi. Plagued by acute hunger, he used to wander about in search of food. Lord Vishnu took the form of an old man, appeared before the poor Brahmin, and asked, "Friend, why are you wandering aimlessly?" The Brahmin replied, "Sir, I am very poor man, unable to bear the pangs of hunger. I beg for alms. Sir, if, if you know a way out of this misery, please call me. Please tell me." Lord Vishnu, who was in the guise of an old man, replied, "O Brahmin, Lord Satyanarayana grants the wishes of all his devotees and removes their sorrows. So you should perform his puja and keep its benefits." Lord Vishnu then explained the details of the Satyanarayana Vrata to the Brahmin and disappeared. The poor Brahmin resolved to perform the puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind fixed on only one thing, namely the puja. That day he got a lot of money with which he bought fruits, milk, curd, and honey and performed the puja with his friends and relatives. With Lord Satyanarayana's grace, he shed his poverty. He lived in a contained life. Every month on the full moon day, he performed the puja and finally attained moksha. Maharshi Suta continued, one day when this Brahmin from Kashi was observing Satyanarayana Vrata, a woodcutter entered his house and asked for water. Seeing the Brahmin performing the puja, the woodcutter inquired about the puja. The Brahmin, who had been the best owed with Lord Vishnu's grace, spoke, "This is called Satyanarayana Vrata. One who observes the Vrata will be blessed by the Lord. I myself have been bestowed with wealth." The woodcutter was delighted to hear this. He learned the proper way to perform the puja, ate the prasada that was offered, and went his way. With Lord Satyanarayana in his mind, the woodcutter resolved that he would observe the vrata with whatever he's going to earn by selling the firewood that day. He went to the part of the city where rich people lived, sold the firewood, and made twice the normal profit. Pleased with his luck, the woodcutter bought bananas, sugar, ghee, milk, curd, honey, and wheat flour and performed the Satyanarayana Puja with his friends and relatives. By Lord Satyanarayana's grace, he too acquired enough wealth, lived comfortably, and finally attained moksha. My turn. Marashi Sutta continued, or best of us ascetics. I will now tell you the story further. In the olden days, there lived a wise king by the name of Ulkamukha. He had mastered all his sense and always spoke to the truth. He used to go to the temple every day and offer gifts to the Brahmins. His lotus-faced wife was a pure and pious woman. One day, the royal couple was performing Satyanarayana Puja at the banks of the river Bhadrashila. At the time, a merchant called Sadhu sailed by. Seeing the king perform some puja, Sadhu stopped his boat, go off, and addressed by the king humbly, "Oh God, would you kindly tell me what are you doing?" With such devotion and concentration, the king replied, "Oh Sadhu, I have no children. In order that I may be blessed with children, am I worshipping the Lord Almighty Satyanarayana?"
On hearing this, Sadhu spoke humbly. O king, please tell me how to perform the puja. I would like to observe the vrata as I too have no children. The king told him all the details. Sadhu returned home and with great joy told his wife that they should perform the Satyanarayana Puja, which will fulfill their desire to have children. He then resolved to perform the puja after the child was born. By the divine grace, Sadhu's wife Lilavati soon conceived, and in due course gave birth to a beautiful girl who was named Kalavati. One day, Lilavati reminded her husband of his promise to perform the Satyanarayana Puja. Sadhu told his wife that he would do the puja at the time of his daughter's wedding, and got busy with his work. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent out messengers to find a suitable bridegroom for his daughter. One of the messengers found a good-natured and handsome boy in a Vaishya family from Kanchannagar. Sadhu found the boy to be a suitable match for his daughter and celebrated her marriage with a great pomp and show. But Sadhu completely forgot about the Satyanarayana Puja, and the Lord placed a curse on Sadhu. Then one day Sadhu went on a business trip with his son-in-law. He stopped to trade in Ratnapur, which was ruled by King Chandraketu. During the time he was in Ratnapur, some thieves robbed the king's treasury and were running away. The king's soldiers followed them in hot pursuit. The frightened thieves threw all the things they had robbed near Sadhu and his son-in-law and escaped. Finding the things of king's treasurers near Sadhu and his son-in-law, the king's soldiers thought that they were the thieves, arrested them and brought them before the king. The king ordered them to be chained and thrown into prison. Because of Lord's Maya, nobody even listened to what Sadhu had to say in his defense. King Chandraketu also confiscated all their merchandise. Lord Satyanarayana's curse did not spare even Sadhu's wife. Some robbers broke into her house and Lilavati lost everything. One day Kalavati was very hungry and went out of the house. She wandered here and there, stopped at a house where Satyanarayana Puja was being performed. She stayed at that place until the puja was finished and ate the prasad that was offered. When she reached home, it was very late in the night. Lilavati asked her where she had been. Kalavati told her mother that she was listening to Satyanarayana Kada in somebody's house. Lilavati at once remembered her husband's promise to perform the puja and resolved to observe the Satyanarayana Vrata herself. She collected all her relatives and friends, prayed to Lord Satyanarayana to forgive their sins. Lord Satyanarayana was pleased with Lilavati's prayers. He appeared before King Chandraketu in his dreams and told him to release the two merchants from prison as they were not the real thieves. If the king failed to do so, Lord Satyanarayana warned that his kingdom, wealth, and children would all disappear. Next morning, the king told his counselors about his dream and ordered Sadhu and his son-in-law to be released and brought before him. The latter were frightened and stood before the king with bowed heads. The king talked to them gently and said, "You too have suffered greatly because of your fate, but now there is nothing to fear." The king returned their merchandise, gave them new clothes and gifts, and bade them goodbye. Chapter 4. Sadhu and his son-in-law loaded their boat with the riches given to them by the king and sailed homewards. Lord Satyanarayana wanted to test Sadhu further. He took the form of an ascetic with a trident, appeared before Sadhu and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana in disguise, Sadhu laughed mockingly and said, "You Brahmin, were you thinking of stealing my things? We do not have any valuables in the boat except leaves and creeper plants." Whereupon Lord Satyanarayana replied, "O Sadhu, so be it." The god then departed in great haste and stood by the seashore.
When Sadhu went into his boat, he discovered to his horror that the boat was filled with leaves and creeper plants, just as he had falsely told the ascetic. Sadhu swooned at the sight, but was revived by his son-in-law, who spoke. This must be the curse of the ascetic. He must be a mystic. Let us go to him and ask for his forgiveness. The two merchants went to the seashore where the ascetic was meditating. They fell at his feet and repeatedly begged for his forgiveness. Pleased by Sadhu's devotion, the Lord said, "Sadhu, do not weep. You suffer because you have broken your promise time and time again." On hearing this, Sadhu prayed to God, "O Lord, even Brahma and other devas drowned in your Maya cannot comprehend your various forms completely. How can I, with my limited ability, comprehend your various forms? I pray according to my limited knowledge. Please show me your true form and bless me." Upon hearing this, God was pleased and granted his wishes by restoring his merchandise in the boat and disappeared. The two merchants then joyfully sailed homewards. On reaching their hometown, they sent a messenger to their wives to inform them of their safe arrival. At that time, Leelavati and Kalavati were performing Satyanarayana Puja. Leelavati quickly finished the puja and asked her daughter to do so. She then hurried to the seashore to meet her husband. Kalavati, in her eagerness to meet her husband, forgot to eat the prasad and rushed to the seashore. This action of hers angered Lord Satyanarayana. He caused the boat and her husband to drown in the sea. Not finding her husband, Kalavati started weeping. All were wonderstruck and frightened. Sadhu was at a loss to know what to do. Thinking that it was Lord Satyanarayana's Maya, he announced to everybody that he would perform Satyanarayana Puja and prayed to Lord Satyanarayana again and again. At this, Lord Satyanarayana, the savior of the sinners, was very pleased and said, "O Sadhu, your daughter did not eat a prasad in her haste to see her husband, and so I made him and the boat disappear. Let her go home and take prasad and return." On hearing this, Kalavati rushed home and ate the prasad. When she returned to the seashore, she found to her joy her husband and the boat. Then Sadhu returned home happily with his relatives, performed Satyanarayana Puja on every full moon day. With God's grace, he enjoyed all the comforts in this world and finally attained salvation. Chapter 5. Maharshi Suta continued. Once there was a king called Tungadwaja who underwent a lot of misery because he refused the Satyanarayana Prasad. One day after hunting, he was resting under a tree. Cowherds were happily performing Satyanarayana Puja nearby. The king in vanity refused the prasad they offered. Then he reached his palace. He found that his kingdom, all his sons, his wealth, and everything had disappeared. Then it occurred to him that Lord Satyanarayana was probably angry with him. He went back to the cowherds, prostrated himself before Lord Satyanarayana, and performed the puja with great devotion. The Lord showered the blessings, and the king regained everything he had lost earlier. He lived happily and reached Vaikunta after his death. Maharishi Suta said, "O holy man, I have narrated to you the Satyanarayana Kada, which was originally told by Lord Vishnu to the Narada Muni. By observing this vrata, mankind can attain salvation in this Kali Yuga. Observance of this vrata can lead to gratification of one's wishes." Thus ended the narration of Maharishi Suta, after which Shanuka and other rishis returned to their respective places.
सत्यनारायणम् उपास्महे नित्यं सत्यज्ञानानन्दमयं सर्वं विष्णुमयं श्रीसत्यनारायणम् उपास्महे नित्यं सत्यज्ञानानन्दमयं सर्वं विष्णुमयं श्रीसत्यनारायणम् उपास्महे नित्यम् वासवादिपूजितं वरमुनिगण भावितं वासवादिपूजितं वरमुनिगण भावितं दासजन परिपालितं भासमान बदरे स्थितं श्री सत्यनारायणम् उपास्महे नित्यं वटुवेषधारिणं वैश्यजादि कारणं कलियुग प्रसन्नादिपूर्णं मत्स्यकूर्मवराहादि दशावतारप्रभावं शङ्खचक्राब्जहस्तं गुरुगुहनुत प्रसिद्धं अस्य कूर्मवराहादि दशावतारप्रभावं शङ्खचक्राब्जहस्तं गुरुगुहनुत प्रसिद्धं श्री सत्यनारायणम् उपास्महे नित्यं सत्यज्ञानानन्दमयं सर्वं विष्णुमयं श्रीसत्यनारायणम् उपास्महे नित्यं Mama. Okay, super. Yeah, everybody can do it. Not everybody? Okay, okay. पवित्रं विदधं पुराणं येन भूतस्तदति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अधिपाप्मानमदादिन्ददेव लोकस्द्वारमच्चिमत्पवित्रं ज्योतिष्मभ्राजमानं महस्वदे अमृतस्य धारा बहुधा दोहमानं चरणं नो लोकेषु धितां ददातु त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव त्वमेव सर्वं मम देव
यत् सकलं परस्मै नारायणाय समर्पयामि नारायणायेति समर्पयामि राजाधिराजाय प्रसह्यदाहिने नमो वयं मे श्रवणाय कुर्महे कमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु भेदाय वै श्रवणाय महाराजाय नमः live off பண்ணலாம் இல்லையா